सर्वकार्येषु सर्वदा। जय तो भारतम जय तो संस्कृतम एपी संस्कृत स्टडीज यूट्यूब चैनल को समस्त को स्वागतम। श्रद्धेय छात्र छात्री माने आज आमे माने आउ एक नूतन अध्याय अवतीर्ण होइछे। आज आमे माने युक्त 2 द्वितीय वर्ष एमएल संस्कृत समस्त अनुच्छेद पठन एवं तार प्रश्नोत्तर गुड़िकर आलोचना करिबा। प्रथमे आमे अनुच्छेद नंबर 9 सेकेंड ईयर हिसाब रे अनुच्छेद 1 जोटा हम तार आम पठन करवा ता फल पर आम तार प्रश्न उत्तर आलोचना करवा। देवाः मानवाः दानवाः च प्रजापतेः पुत्राः एकदा ते पीतरं प्रजापतिम् उपसृत्य प्रार्थयामासुः भगवन् अस्मभ्यम् उपदेशं देहि। प्रजापति द इति त्रिवारं सूत्ररूपेण उच्चारितवान्। एतेन ते सन्तुष्टाः। देवाः उपदेश सूत्रं ज्ञातवन्तः। ते स्वर्गे सुखरताः विलासप्रियाः। तेषां कृते आत्मनिग्रह आवश्यकः। दाम्यत इन्द्रियदमनं कुरुत इति अर्थं ते गृहीतवन्तः। मानवाः स्वार्थपराः दानविमुखः। तेषां निमित्तं दानं प्रयोजनीयम्। अतः दत्त दानादीना परोपकारं कुरुत इति अर्थं ते अवगतवन्तः। दानवाः निष्ठुराः हिंसापरायणाः। तदर्थं दया हि परमो धर्मः। अतः दयध्वम् इति अर्थं ते ज्ञातवन्तः। प्रजापतेः वाणी द इति निर्गता। दाम्यत दत्त दयध्वम् इति नीतिवाणी गगने गुञ्जन्ति अमूल्यं जीवन दर्शनम् उपदिशति। स्वार्थात्मिका प्रवृत्तिः निवृत्तिस्तु परामता। जीवा यही अनुच्छेद आधारित प्रश्नोत्तर आलोचना करिवा। के प्रजापति पुत्राः देवाः मानवाः दानवाः च प्रजापतेः पुत्राः। प्रजापतेः पुत्राः किं प्रार्थयामासु। प्रजापते पुत्राः भगवन् अस्मभ्यम् उपदेशं देहि इति प्रार्थयामासु। प्रजापतिः कं वर्णं त्रिवारम् उच्चारितवान्। प्रजापतिः द इति वर्णं त्रिवारम् उच्चारितवान्। देवाः कीदृशाः। देवाः स्वर्गे सुखरताः विलासप्रियाः। प्रथमदस्य को अर्थः। प्रथमदस्य दाम्यत इन्द्रियदमनं कुरुत इति अर्थः। तापर अछि केषां कृते दानं प्रयोजनीयं। मानवानां कृते दानं प्रयोजनीयम्। मानवाः द्वितीयदस्य कम् अर्थं ज्ञातवन्तः। मानवाः द्वितीयदस्य दत्त दानादीना परोपकारं कुरुत इति अर्थं ज्ञातवन्तः। दानवाः कीदृशाः। तदर्थं को धर्मः। दानवाः निष्ठुराः हिंसापरायणाः। तदर्थं दया हि परमो धर्मः। तापरे दानवाः दस्य कम अर्थं गृहीतवन्तः। दानवाः दस्य दयध्वम् इति अर्थं गृहीतवन्तः। प्रजापति नीतिवाणी किम् उपदिशति। प्रजापति नीतिवाणी अमूल्य जीवन दर्शनम् उपदिशति। अत्र विषये का नीति शिक्षा प्राप्यते। अत्र विषये इयं नीति शिक्षा प्राप्यते स्वार्थात्मिका प्रवृत्ति ही निवृत्तिस्तु परामता। ता परवर्ती समय आमे जिबा अनुच्छेद नंबर 10 द्वितीय वर्ष हिसाब रे अनुच्छेद नंबर 2 प्रथमे पठन करिनवा तापरे प्रश्नोत्तर को जिबा पठन करिवा। एकस्मिन् तपोवने कश्चित् ऋषिः आसीत्। तस्य अनेके शिष्याः। कदाचित् गुरुः उपदिष्टवान् सर्वप्राणिषु भगवान् अस्ति अतः समभाव सर्वत्र दर्शनीयः। एकदा कश्चित् शिष्यः मार्गे गच्छति स्म। एकः मदोन्मत्तः गजः आगच्छति। अपसर इति कोलाहलः श्रुतः। स शिष्यः चिन्तितवान् गजः भगवत् स्वरूपः अतः धावते न किम्। गजोपरि हस्तिपकः शीघ्रं धाव इति निर्देशं कृतवान्। किन्तु शिष्यः अविचलितः तत्र स्थितः। गजः शुण्डया शिष्यम् उत्क्षिप्य दूरे निक्षिप्तवान्। शिष्यः आहतः चेतनाहीनः च जातः। तस्य सहपाठिनः तं नीत्वा उपचारं कृतवन्तः। शिष्यः स्वस्थः सन् गुरुं पृच्छति, गुरो गजः भगवत् स्वरूपः स कथम् इत्थं कृतवान्।
गुरुः पृष्टवान् हस्तिपकः अपि भगवत्स्वरूपः तस्य वचनं कथं न श्रुतं। स च कथितवान् वत्स सर्वजलं न गङ्गाजलं समुद्रजलमपि जलं किन्तु न पानयोग्यम्। अतएव सज्जन असज्जनः इति भेदः अस्ति। अतः तद्भेदं ज्ञात्वा एव कार्यं सम्पादनीयम्। ज्ञानं भार क्रियां विना। प्रश्नोत्तर को जीवा। ऋषिः कुत्र निवसति? ऋषिः कस्मिंश्चित् तपोवने निवसति। गुरुः शिष्यान् किम् उपदिष्टवान्? गुरुः शिष्यान् उपदिष्टवान् सर्वप्राणिषु भगवान् अस्ति, अतः समभावः सर्वत्र प्रदर्शनीयः। मार्गे किमर्थं कोलाहलः श्रुतः? मार्गे एकः मदोन्मदः गजः आगच्छति, अतः कोलाहलः श्रुतः। शिष्यः धावनार्थं कथं विमुखः जातः? शिष्यः गज अपि भगवत्स्वरूपः इति चिन्तयित्वा धावनार्थं विमुखः जातः। हस्तिपकः कीदृशं निर्देशं कृतवान्? हस्तिपकः शीघ्रं धाव इति निर्देशं कृतवान्। गजः शिष्यस्य कां दशां कृतवान्? गजः शिष्यं शुण्डया उत्क्षिप्य दूरे निक्षिप्तवान्, येन सः आहतः चेतनाहीनः च जातः। आहत शिष्यस्य सहपाठिनः किं कृतवन्तः? आहत शिष्यस्य सहपाठिनः तं नीत्वा उपचारं कृतवन्तः। संज्ञां प्राप्य शिष्यः गुरुं किम् अपृच्छत्? संज्ञां प्राप्य शिष्यः गुरुम् अपृच्छत्, गुरो गजः भगवत्स्वरूपः, स कथम् इत्थं कृतवान्? गुरोः कीदृशम् उत्तरं दत्तवान्? गुरुः उत्तरं दातुं पृष्टवान्, हस्तिपकः अपि भगवत्स्वरूपः, तस्य वचनं कथं न श्रुतं? गुरु कं दृष्टान्तं प्रददौ? गुरु इदं दृष्टान्तं प्रददौ, वत्स सर्वजलं न गङ्गाजलं समुद्रजलमपि जलं न तु पानयोग्यम्। अत्र का नीतिशिक्षा लभ्यते? अत्र इयं नीतिशिक्षा लभ्यते ज्ञानं भार क्रियां विना। परवर्ती अनुच्छेद। पुरा कश्चित् चित्रकला प्रियः नृपः आसीत्। सः कलाकारान् सम्मानयति स्म। एकदा द्वौ चित्रकरौ आगतौ। एकः कथितवान्, अहं महाभारतचित्रं करोमि, तदर्थं 10 वर्षाणि अपेक्षितानि। द्वितीयः कथितवान्, अहं गुप्तं किमपि चित्रं रचयामि, तदर्थम् अनुमतिः दीयते चेत् स्वकलाम् अन्ते दर्शयामि। तत्र भित्तिद्वयं परस्परम् अभिमुखम् अस्ति। एकस्य प्रथमः महाभारतचित्रं करोतु, द्वितीयः अपरत्र लिखतु इति राजादेशः आसीत्। एवं 10 वर्षाणि व्यतीतानि। चित्रोन्मोचनस्य कालः आगतः। पूर्वं राजा प्रथमस्य चित्रं दृष्टवान्। सः महाभारतस्य चित्रं विलोक्य चमत्कृतः, अद्भुतं कलां प्रशंसितवान्। द्वितीयः राजसमीपम् आगत्य उक्तवान्, महाराज, मम चित्रमपि सम्पन्नं, जवनिकाम् अपसारयतु भवान्। तत्रापि प्रथमस्य चित्रस्य अविकलं रूपं दृश्यते, कोऽपि भेदः न ज्ञायते। राजा कारणं पृष्टवान्। द्वितीयचित्रकरः विनीतं निवेदितवान्, महाराज, न मया चित्रं लिखितं, केवलं 10 वर्षाणि भित्तेः संस्कारः कृतः। तेन भित्तिः दर्पण इव दृश्यते, यत्र चित्रम् अविकलं प्रतिफलितं दृश्यते। राजा उभयोः कलाकारयोः पटुतां विलोक्य पारितोषिकं दत्तवान्। भित्तिः यथा निर्मला तथैव मनः निर्मलं चेत् तत्र आदर्शपुरुषाणां चरितानि अपि प्रतिफलितानि भविष्यन्ति। प्रश्नोत्तर। पुरा कीदृशः नृपः आसीत्? स किं करोति स्म? पुरा कश्चित् चित्रकलाप्रियः नृपः आसीत्। सः कलाकारान् सम्मानयति स्म। प्रथमचित्रकरः किं कथितवान्? प्रथमचित्रकरः कथितवान्, अहं महाभारतचित्रं करोमि, तदर्थं 10 वर्षाणि अपेक्षितानि। द्वितीयचित्रकरः किं निवेदयामास? द्वितीयचित्रकरः निवेदयामास, अहं गुप्तं किमपि चित्रं रचयामि, तदर्थम् अनुमतिः दीयते चेत् स्वकलाम् अन्ते दर्शयामि। को राजादेशः आसीत्? प्रथमः चित्रकरः प्रथमस्यां भित्तौ महाभारतचित्रं करोतु, अपरस्यां भित्तौ द्वितीयः चित्रकरः लिखतु इति राजादेशः आसीत्। राजा पूर्वं प्रथमस्य कीदृशीं कलां दृष्टवान्? राजा पूर्वं प्रथमस्य अद्भुतां कलां
दृष्टवान् महाभारतरूपी अद्भुतं कलं दृष्टवान् प्रथमस्य चित्रे कस्य चित्रं लिखितं प्रथमस्य चित्रे महाभारतस्य चित्रं लिखितं द्वितीयस्य कीदृशं चित्रं राजा अपश्यत् द्वितीयस्य चित्रे प्रथमचित्रकरेण अंकितस्य चित्रस्य अविकलं प्रतिफलनं राजा अपश्यत् द्वितीयचित्रकरः किम् अकरोत् द्वितीयचित्रकरः केवलं 10 वर्षाणि भित्तेः संस्कारं कृतवान् राजा उभयोः चित्रकरयोः पटुतां विलोक्य किं कृतवान् राजा उभयोः चित्रकरयोः पटुतां विलोक्य पारितोषिकं दत्तवान् अस्य विषयस्य का नीतिशिक्षा अस्य विषयस्य इयं नीतिशिक्षा भित्तिः यथा निर्मला तथैव मनः निर्मलं चेत् तत्र आदर्शपुरुषाणां चरितानि अपि प्रतिफलितानि भविष्यन्ति। परवर्ती अनुच्छेद एकदा कश्चित् वणिक् व्यापारनिमित्तम् उष्ट्रेण यात्रां कृतवान् एवं मार्गे गमनकाले रात्रिः अभवत् ग्रामः दूरे आसीत् किमपि आश्रयस्थलं न प्राप्तवान् रात्रियापनार्थं सः स्वशिबिरं स्थापितवान् समीपस्थे स्तम्भे उष्ट्रस्य बन्धनं कृतवान् रात्रौ आहारं कृत्वा निद्रां गतवान् गभीररात्रौ शीतं प्रबलम् अभवत् उष्ट्रः शीतम् असहमानः स्वामिनं प्रार्थयामास स्वामिन् शीतम् असह्यं शिबिरस्य कोणे स्वमुखं स्थापयामि कृपां करोतु भवान् दयाळुः स्वामी अनुमतिं दत्तवान् अनन्तरं गृहप्रवेशाय अनुमतिं याचितवान् अनुमतिः प्राप्ता ततः स्वपादप्रवेशार्थम् उष्ट्रः प्रार्थितवान् एवम् उष्ट्रः क्रमशः सकलं शरीरं तत्र प्रावेशयत् बहिर्गमनाय स्वामिनं निर्दिष्टवान् यतः तत्र द्वयोः कृते स्थानं नासीत् कुण्ठितं स्वामिनं विलोक्य उष्ट्रः तं पादेन ताडयित्वा बहिष्कृतवान् सचेतनो वणिक् अधुना चिन्तयति आदौ एव दुर्जनः दूरे स्थापनीयः नो चेत् विपत्तिः आगमिष्यति। ଏହି ଅନୁଚ୍ଛେଦର ପ୍ରଶ୍ନୋତ୍ତର ଆଲୋଚନାକୁ ଯିବା। ବଣିକ୍ କେନ କିମर्थं ଯାତ୍ରାं कृतवान् ବଣିକ୍ उष्ट्रेण व्यापार निमित्तं यात्रां कृतवान् गमनकाले रात्रौ वणिक् किं कृतवान् गमनकाले रात्रौ वणिक् किमपि आश्रयस्थलं न प्राप्य रात्रियापनार्थं स्वशिबिरं स्थापितवान् उष्ट्रबन्धनात् परं तापरे अछि वणिक् कुत्र उष्ट्रस्य बन्धनं चकार वणिक् समीपस्थे स्तम्भे उष्ट्रस्य बन्धनं चकार उष्ट्रबन्धनात् परं वणिक् किं कृतवान् उष्ट्रबन्धनात् परं वणिक् रात्रौ आहारं कृत्वा निद्रां गतवान् गभीररात्रौ किम् अभवत् गभीररात्रौ शीतं प्रबलम् अभवत् प्रथमम् उष्ट्रः स्वामिनं किं प्रार्थयामास प्रथमम् उष्ट्रः शीतम् असहमान शिबिरस्य कोणे स्वमुखस्थापनार्थं प्रार्थयामास मुखप्रवेशात् परम् उष्ट्रः किं कृतवान् मुखप्रवेशात् परम् उष्ट्रः शिबिरमध्ये स्वगृहप्रवेशाय अनुमतिं याचितवान् क्रमेण उष्ट्रः किम् अकरोत् क्रमेण उष्ट्रः शिबिरमध्ये स्वस्य सकलं शरीरं प्रावेशयत् स्वशरीरप्रवेशात् परम् उष्ट्रः किम् अकरोत् स्वशरीरप्रवेशात् परम् उष्ट्रः स्वामिनं बहिर्गमनाय निर्दिष्टवान् यतः तत्र अर्थात् शिबिरमध्ये द्वयं कृते स्थानं नासीत् अत्र का नीतिशिक्षा लभ्यते अत्र इयं नीतिशिक्षा लभ्यते आदौ एव दुर्जनः दूरे स्थापनीय नो चेत् विपत्तिः आगमिष्यति। परवर्ती अनुच्छेद कस्मिंश्चित् अधिष्ठाने देवशर्मा इति जनः प्रतिवसति स्म तस्य भार्या सूतश्च आस्ताम् तस्य गृहे नकुलशिशुः अपि आसीत् सूतवत्सला माता सूतेन सह नकुलम् अपि पोषयामास एकदा सा जलकुम्भमादाय जलार्थं तडागं गतवती सा गृहरक्षणार्थं देवशर्माणम् उक्तवती देवशर्मा निमन्त्रणम् आसाद्य सत्वरं निर्गतः अत्रान्तरे दैववशात् कृष्णसर्पो बिडात् निष्क्रान्तः नकुलशिशुः भ्रातुः रक्षार्थं सर्पेण सह युद्धं कृत्वा तं खण्डशः कृतवान् माता तडागात् आगत्य रुधिरक्लिन्नं मुखं विलोक्य शङ्कितचित्ता अनेन दुरात्मना मे सूतः भक्षितः इति विचिन्त्य
कोपात् तस्योपरि तं जलकुम्भं निक्षिप्तवती। गृहाभ्यन्तरम् आगत्य सूतं सुप्तं दृष्टवती। समीपे कृष्णसर्पं खण्डशः कृतम् अवलोक्य पुत्रकल्पनकुलस्य बद्धशोकेन आत्मशिरोः वक्षस्थलं च ताडितवती। अतः सुष्ठु उच्यते अपरीक्ष्य न कर्तव्यम् अपि च सहसा विदधित न क्रियम्। जेवा प्रश्नोत्तरालोचना करिवा। कस्मिंश्चित् अधिष्ठाने कः प्रतिवसति स्म? कस्मिंश्चित् अधिष्ठाने देवशर्मा इति जनाः प्रतिवसति स्म। देवशर्मणः गृहे के आसन्? देवशर्मणः गृहे देवशर्मा, तस्य भार्या, तस्य सुतः, नकुलशिशुः च आसन्। देवशर्मा पत्नी कस्य कस्य पोषणं चकार? देवशर्मा पत्नी स्वसुतस्य नकुलशिशोः च पोषणं चकार। देवशर्मा भार्या देवशर्माणं किम् अवदत्? देवशर्मा भार्या देवशर्माणं गृहरक्षणार्थम् अवदत्। देवशर्मा भार्या कुत्र कथं गतवती? देवशर्मा भार्या तडागं जलार्थं गतवती। नकुलशिशुः कथं भ्रातरम् अरक्षत्? नकुलशिशुः बिळात् निष्क्रान्तेन कृष्णसर्पेण सह युद्धं कृत्वा तं खण्डशः कृत्वा च स्वभ्रातरम् अरक्षत्। देवशर्मा पत्नी रुधिरक्लेन्न मुखं नकुलं विलोक्य किं कृतवती? देवशर्मा पत्नी रुधिरक्लेन्न मुखं नकुलं विलोक्य अनेन दुरात्मना मे सुत भक्षित इति विचिन्त्य तस्योपरि तं जलकुम्भं निक्षिप्तवती। देवशर्मा पत्नी कुत्रागत्य कीदृशं सूतं दृष्टवती? देवशर्मा पत्नी गृहाभ्यन्तरम् आगत्य सूतं सुप्तं दृष्टवती वा सुप्तं सूतं दृष्टवती। देवशर्मा भार्या नकुलबद्ध शोकेन किं कृतवती? देवशर्मा भार्या नकुलबद्ध शोकेन स्वस्य शिरः वा आत्मशिरः वक्षस्थलं च ताडयित्वा शोचनं कृतवती। अत्र विषये का नीतिशिक्षा? अत्र विषये इयं नीतिशिक्षा सहसा विदधित न क्रिया अपि च अपरीक्ष्य न कर्तव्यम्। परवर्ती अनुच्छेद। सर्वे मानवाः न समानाः, केचन कुटिलाः दुर्जनाः, केचन सरलाः सज्जनाः। मानवस्य यथार्थदृष्टे अभावेन सत्प्रकृतयः तथा न प्रतीयन्ते। दुर्जनाः अपि मिथ्यारूपम् अभिनयन्तः सरलस्वभावाः विभासन्ते। तस्मात् आपातप्रतीयमानं रूपं न सहसा विश्वसनीयम्। कस्यापि विषये विना विवेकं मतं न पोषणीयम्। एकदा कस्य साधुः भिक्षासंग्रहार्थं कमपि ग्रामं गच्छति स्म। कस्मिंश्चित् गोचरे भ्रमतः तस्य दृष्टिपथं कोऽपि मेषः आगतः। विचित्रवेषं साधुं विलोक्य भृशं कुपितः स मस्तकम् अवनमयन् प्रचण्डघाताय कतिचित् पदानि पश्चात् गतवान्। साधुः तस्य ईदृशं व्यवहारं दृष्ट्वा व्यचारयत्, अहो साधु स्वभावः शिष्टश्च अयं प्राणी, पुण्यनिधिं मां दृष्ट्वा एव गुणज्ञः अयम् अभिवादनाय स्वमस्तकम् अवनमयति। तस्मिन्नेव क्षणे तं प्रचण्डम् अभ्यसरत् मेषः। एकेनैव मेषमुण्डाघातेन साधु भूमौ अलुठत्। अपात्रेषु उच्चमतपोषणं दुर्गतिकारणमेव। प्रश्नोत्तरालोचना करिवा। मानवाः कीदृशाः भवन्ति? मानवाः सर्वे मानवाः न समानाः, केचन कुटिलाः दुर्जनाः, केचन सरलाः सज्जनाः च। सत्प्रकृतय जनाः तथा कथं न प्रतीयन्ते। मानवस्य यथार्थ दृष्टे अभावेन सत्प्रकृतय जनाः तथा न प्रतीयन्ते। के किम् अभिनयन्ति? दुर्जनाः अपि मिथ्यारूपम् अभिनयन्ति। कीदृशं रूपं सहसा न विश्वसनीयम्। आपातप्रतीयमानं रूपं न सहसा विश्वसनीयम्। कथं मेषः साधोः दृष्टिपथारूढः बभूव। यदा कश्चित् साधु भिक्षासंग्रहार्थं कमपि ग्रामं गत्वा कस्मिंश्चित् गोचरे भ्रमति स्म, तदा मेषः साधोः दृष्टिपथारूढः बभूव। कीदृशं साधुं दृष्ट्वा मेषः कुपितः। विचित्रवेषं साधुं दृष्ट्वा मेषः कुपितः। साधुं विलोक्य मेषः कीदृशीं प्रतिक्रियां दर्शितवान्। साधुं विलोक्य मेषः
भृशं कुपितः सन् स्वमस्तकम् अवनमयन् प्रचण्डघाताय कतिचित् पदानि पश्चात् गतवान्। साधु मेषस्य ईदृशं व्यवहारं दृष्ट्वा किं व्यचारयत्। साधु मेषस्य ईदृशं व्यवहारं दृष्ट्वा मनसि व्यचारयत्, अहो साधु स्वभावशिष्टश्च अयं प्राणी पुण्यनिधि मां दृष्ट्वा एव गुणज्ञः अयम् अभिवादनाय स्वमस्तकम् अवनमयति। कथं साधु भूमौ अलुठत्। एकेनैव मेषमुण्डाघातेन साधुः भूमौ अलुठत्। अत्र का नीतिशिक्षा लभ्यते। अत्र इयं नीतिशिक्षा लभ्यते अपात्रेषु उच्चमतपोषणं दुर्गतिकारणम् एव। परवर्ती अनुच्छेद। कस्मिंश्चित् राज्ये महेन्द्र नाम भूपतिः आसीत्। सः न्यायशीलः उदारः च। एकदा सः मन्त्रिभिः सह राज्यस्य परिक्रमं करोति स्म। तत्र सः दृष्टवान् यत् कश्चित् वृद्धः माळी उपवने क्षुद्रम् आम्रतरुं रोपयति। राजा तत् उपवनं गतवान्। तं माळिनं पृष्टवान्, किं त्वमत्र सेवकः अथवा स्वामी। माळी उक्तवान्, नाहं कुत्र सेवारतः। इदम् उपवनं मम पूर्वजानां पितृपितामहानां। राजा अवदत्, किं त्वं चिन्तयसि। अस्य वृक्षस्य फलभक्षणाय त्वं जीविष्यसि। आम्रवृक्षः महता कालेन फलं ददाति इति प्रसिद्धम्। वृद्धमाळी नरपतेः वचनं श्रुत्वा अकथयत्, अहं जेभ्यः वृक्षेभ्यः फलानि आस्वादयामि ते वृक्षाः न मया रोपिताः। अन्यरोपितवृक्षाणां फलानि अहं भक्षयामि। अहमपि अन्यस्य हेतोः फलवृक्षं रोपयामि। फलवृक्षरोपणे परार्थता हि अस्माकं चिराचरिता नीतिः। न कोऽपि स्वयं स्वार्थाय वृक्षं रोपयति। नरपतिः माळिनः श्लाघेन विचारेण सन्तुष्टः तं पुरस्कारैः संवर्धितवान्। अतः सुष्ठु वक्तुं शक्यते क्रियापरार्थाय च पुण्यसाधिका। प्रश्नोत्तर। को नाम भूपतिः स कीदृशः आसीत्। महेन्द्र नाम भूपतिः सः न्यायशीलः उदारः च आसीत्। भूपतिः कैः सह राज्य परिक्रमाम् अकरोत्। भूपतिः मन्त्रिभिः सह राज्य परिक्रमाम् अकरोत्। राज्य भ्रमण काले राजा किं दृष्टवान्। राज्य भ्रमण काले राजा इदं दृष्टवान् यत् कश्चित् वृद्धमाळी उपवने क्षुद्रम् आम्रतरुं रोपयति। राजा उपवने माळिनं किं पृष्टवान्। राजा उपवने माळिनं पृष्टवान्, किं त्वमत्र सेवकः अथवा स्वामी। माळी राजानं किम् उक्तवान्। माळी राजानं उक्तवान्, नाहं कुत्र सेवारतः। इदम् उपवनं मम पूर्वजानां पितृपितामहानाम्। आम्रवृक्षस्य फलदानविषये किं प्रसिद्धम्। आम्रवृक्षः महता कालेन फलं ददाति इति प्रसिद्धम्। नरपतेः वचनं श्रुत्वा वृद्धमाळी किम् अकथयत्। नरपतेः वचनं श्रुत्वा वृद्धमाळी अकथयत्, अहं जेभ्यः वृक्षेभ्यः फलानि आस्वादयामि ते वृक्षा न मया रोपिताः। अन्यरोपितवृक्षाणां फलानि अहं भक्षयामि। अहमपि अन्यस्य हेतोः फलवृक्षं रोपयामि। फलवृक्षरोपणे परार्थता हि अस्माकं चिराचरिता नीतिः। न कोऽपि स्वयं स्वार्थाय वृक्षं रोपयति। परवर्ती प्रश्न। का चिराचरिता नीतिः। फलवृक्षरोपणे परार्थता हि अस्माकं चिराचरिता नीतिः। पूर्ववर्ती प्रश्न भितरे ही प्रश्न उत्तर आसूची। माळी विचारेण सन्तुष्टः नृपः किं कृतवान्। माळी विचारेण सन्तुष्टः नृपः तं पुरस्कारैः संवर्धितवान्। शेष प्रश्न। अत्र का नीतिशिक्षा प्राप्यते। अत्र इयं नीतिशिक्षा प्राप्यते क्रियापरार्थाय च पुण्यसाधिका। शेष अनुच्छेद। कस्मिंश्चित् वने सिंहः व्याघ्रः च आस्ताम्। सिंहः क्रमशः वृद्धः सञ्जातः। व्याघ्रः कनीयन् सबलः च आसीत्। वृद्धमपि सिंहः व्याघ्रः बिभेति। सिंहः वृद्धोऽपि व्याघ्रापेक्षया बलीयान्। अतः व्याघ्रः सिंहेन सह मैत्रीं कृत्वा अतिष्ठत्। कदाचित् वनमध्ये ताभ्यां किञ्चिदपि भोजनं नासादितम्। बुभुक्षया पीडितौ। सौभाग्यात् एकदा समक्षं चरन्तं क्षुद्रं हरिणं तौ दृष्टवन्तौ। व्याघ्रौ उक्तवान्,
अहम द्रुतचलने समर्थः अहम अतः अहम हरिणं धरामि भवान् नाडीबन्धोपरि सावधानं तिष्ठतु जेन तेन मार्गेण हरिणः द्रुतधावनं कृत्वा आत्मानं न गोपाय सिंहः तथा कृतवान् व्याघ्रः हरिणम् अभ्यपतत् तं च धृतवान् सिंह व्याघ्र च उभौ क्षुधार्तौ आहारस्तु स्वल्पः उभयोः तद्भक्षणे लोभः जातः व्याघ्र उक्तवान् स्वयम् अहं हरिणं धृतवान् अतः स ममैव भक्षणीयः सिंहः उक्तवान् अहं पशुपति वनराज अतः स मम आहारः त्वं चलनसमर्थः अतः धावित्वा अन्यं जन्तुं गृहाण एवं द्वयोर्मध्ये विवादः जातः आहारं त्यक्त्वा परस्परम् आक्रमणं कृतवन्तौ नखैः दशनैः च परस्पराघातेन क्षतौ रक्ताक्तौ उभौ निश्चलौ सञ्जातौ एकः शृगालः एतदृश्यं गुप्तं पश्यति स्म सः बहिरागत्य हरिणं स्वदशनमध्ये स्थापयित्वा द्रुतं पलायितवान् अतः सुष्ठु उच्यते द्वयोर्विवादे तृतीयस्य लाभः यत्र बन्धुता सहयोगश्च तत्र कदापि भेदभावः विवादः वा न स्पृहणीयः प्रश्नोत्तरालोचना सिंह व्याघ्रौ कुत्रौ आस्ताम् सिंह व्याघ्रौ कस्मिंश्चित् वने आस्ताम् किमर्थं व्याघ्रः वृद्धसिंहात् बिभेति सिंह वृद्धोऽपि व्याघ्रापेक्षया बलियान् अतः व्याघ्रः वृद्धसिंहात् बिभेति व्याघ्र किं कृत्वा अतिष्ठत् व्याघ्रः सिंहेन सह मैत्रीं कृत्वा अतिष्ठत् विना भोजनं सिंहव्याघ्रौ किंभूतौ जातौ विना भोजनं सिंहव्याघ्रौ बुभुक्षया पीडितौ सिंह नाड़ीबन्धोपरि तिष्ठतीति व्याघ्र कथम् उक्तवान् सिंहः नाड़ीबन्धोपरि तिष्ठतीति व्याघ्र उक्तवान् यतः तेन मार्गेण हरिणः द्रुतधावनं कृत्वा आत्मानं न गोपाय केन प्रकारेण व्याघ्रः हरिणं धृतवान् व्याघ्रः द्रुतधावनं कृत्वा हरिणम् अभ्यपतत् तं च धृतवान् किमर्थं सिंहव्याघ्रयोः मृगभक्षणे लोभः जातः सिंहव्याघ्रयोः मृगभक्षणे लोभः जातः यतः तौ उभौ क्षुधार्तौ आहारं स्वायत्तं कृत्वा व्याघ्र किम् उक्तवान् आहारं स्वायत्तं कृत्वा व्याघ्रः उक्तवान् स्वयम् अहं हरिणं धृतवान् अतः स ममैव भक्षणीयः सिंहव्याघ्रं किम् उक्तवान् सिंहव्याघ्रम् उक्तवान् अहं पशुपतिः वनराजः अतः स मम आहारः त्वं चलनसमर्थः अतः धावित्वा अन्यं जन्तुं गृहाण कथम् उभौ निश्चलौ जातौ यदा खाद्यार्थम् उभयोर्मध्ये विवादः जातः आहारं त्यक्त्वा परस्परम् आक्रमणं कृतवन्तौ नखैः दशनैः च परस्पराघातेन क्षतौ रक्ताक्तौ उभौ निश्चलौ सञ्जातौ शृगालः किं कृतवान् यदा व्याघ्रशृङ्गयोः कलहं जातम् उभौ परस्पराघातेन रक्ताक्तौ निश्चलौ सञ्जातौ तदा तदृश्यं तदा शृगालः तदृश्यं गुप्तं पश्यति स्म ततः सः बहिरागत्य हरिणं स्वदशनमध्ये स्थापयित्वा द्रुतं पलायितवान् शेषप्रश्न अत्र का नीतिशिक्षा लब्धा अत्र इयं नीतिशिक्षा लब्धा द्वयोर्विवादे तृतीयस्य लाभः यत्र बन्धुता सहयोगश्च तत्र कदापि भेदभावः विवादः वा न स्पृहणीयः एई थिला द्वितीय वर्षर समस्त 8 अनुच्छेदर पठन ओ प्रश्नोत्तर आलोचना पूर्व यह चैनल तरफ प्रति अनुच्छेद को विशद भाव में व्याख्यान सह प्रश्नोत्तर आलोचना करा जायछि। प्रथमे वर्ष आरंभ में जितेबाला आम पठन करुचे सेतेबाला आम सही एपिसोड गुड़ी को जाई तार प्रांजलता भाव में आम ताको बुझिबा दरकार एवं तार प्रश्नोत्तर को बुझी नेबा दरकार किंतु जो आम परीक्षा को जाऊे सेतेबाला अल्प समय भितर आम आमर कोर्स थिबा समस्त अनुच्छेद को पढ़िबा एवं प्रश्नोत्तर जानिबा पाई ही एही एपिसोड करागला जेउथरे ही आम परीक्षा समय ही अल्प समय प्रयोग करी
ବା ଦେଇ ଧ୍ୟାନପୂର୍ବକ ସମସ୍ତ ଅନୁଚ୍ଛେଦର ପ୍ରଶ୍ନ ଜାଣି ନେଇପାରିବା। ତେଣୁକରି ଏଇଭଳି ବ୍ୟବସ୍ଥା ତୁମର ପଠନାର୍ଥେ ପରୀକ୍ଷା ସମୟରେ ଅତ୍ୟନ୍ତ ଆବଶ୍ୟକ ମଣି କରାଗଲା। ଏଭଳି ବ୍ୟବସ୍ଥା ତୁମ ପାଇଁ ସାହାଯ୍ୟପ୍ରଦ ବା ଲାଭପ୍ରଦ ହେଉଥିଲେ ନିଶ୍ଚିତ ଭାବରେ ତୁମମାନେ ଏହି ଚ୍ୟାନେଲକୁ ଲାଇକ୍, ସବସ୍କ୍ରାଇବ୍ ଓ ସେୟାର କରି ଉତ୍ସାହିତ କରିବ ବୋଲି ମୋର ଆଶା ବିଶ୍ୱାସ। ଧନ୍ୟବାଦ।